गुरुभ्यो नमः। हरिः ॐ। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। ॐ अस्य श्रीरुद्राय प्रश्नमहामन्त्रस्य अघोर ऋषिः, अनुष्टुप्छन्दः, सङ्कर्षणमूर्तिस्वरूपो व्योऽसावादित्यः, परमपुरुषस्य एष रुद्रो देवता। नमः शिवायेति शिवतरारेति शक्तिः, महादेवायेति कीलकं। श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोदयिषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या त इषुः शिवतमा शिवं बभूव ते धनुः शिवा शरव्या तव तया नो रुद्र मृडय। या ते रुद्र शिवा तनुरघो रघोरा पापकाशिनी तया नस्तनुवाचं तमया गिरिशं ताभिचाकशीः। यामिषुं गिरिशं सहस्ते विभर्ष्यस्तवे शिवां गिरिव्रतां कुरु माहि गुंसे पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाक्षा वदामसि यथा नः सर्वमिज्जगत यक्ष्मगुं सुमनासत्। अत्यवोचदधि वक्ता प्रथमो दैव्योऽभिषक् अहिंगश्च सर्वान् जम्बयं सर्वाश्च यातु धान्यः। असौ व्यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षु श्रुतां सहस्रशो वैशागुं हेडयीमहे। असौ व्यो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अतो दे अस्य सत्त्वानोगं तेभ्यो परन्नमः। प्रभुञ्चदन्वनस्तमुभयो रात्रिभोज्यां याश्च ते हस्तैषवः पतारा भगवो वपा अवतत्यदनुस्वगुं सहस्राक्षशतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव। विद्यन्धनुकपर्विनो विशल्योपालवागुन्ता अनेशन्नस्येषव आधुनस्य निसङ्गतिः। या ते मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधायानाददाय धृष्णवे मुभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिहेधन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अतो यदि सुधिस्तवारे अस्मन्निदेहितम्। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाद्रि कालादिकालाय रुद्रादिनीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। Happy New Year to all. Thank you all.